भूस्तुति। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। सङ्कल्पकल्पलतिकाम् अवधिं क्षमायाः स्वेच्छावराहमहिषीं सुलभानुकम्पां विश्वस्य मातरम् अकिञ्चनकामधेनुं विश्वम्भरामशरणः शरणं प्रपद्ये। त्वां या हृतिः प्रथमतः प्रणवः प्रियं ते संवेदयत्यखिलमन्त्रगणस्थमेव इत्थं प्रतीतिविभवाम् इतरेष्विदानीं स्तोतुं यथावदवनेक इवार्हति त्वां नित्यं हिताहितविपर्ययबद्धभावे त्वद्वीक्षणैकविनिवर्त्य बहुव्यपाये मुग्धाक्षरैरखिलधारिणि मोदमाना मातस्तनन्धय धियं मयि वर्तयेथाः। सङ्कल्पकिङ्कर चराचरचक्रवालं सर्वार्तिशायिनम् अनन्तशयस्य पुंसः भूमानमात्मविभवैः पुनरुक्तयन्ती वाचामभूमिरपि भूमिरसि त्वमेका वेधस्तृणावधिविहारपरिच्छदं ते विश्वं चराचरतया व्यतिभिद्यमानम् अम्ब त्वदाश्रिततया परिपोषयन्ती विश्वम्भरस्य दयितासि तदेकनामा सर्वं सहेत्यवनिरित्य चलेति मातः विश्वम्भरेति विपुलेति वसुन्धरेति अन्यानि चान्यविमुखान्यभिधानवृत्त्या नामान्यमूनि कथयन्ति तवानुभावं तापान् क्षिपन् प्रसवितासु मनोगणानां प्रच्छाय शीतलतलः प्रदिशन् फलानि त्वत्सङ्गमाद्भवति माधविलब्धपोषः शाखाशतैरधिगतो हरिचन्दनोऽसौ स्मेरेण वर्धितरसस्य मुखेन्दुना ते निस्पन्दतां विजहतो निजया प्रकृत्या विश्रान्तिभूमिरसि तत्त्वतरङ्गपङ्क्तेः वेलेव विष्णुजलधेरपृथग्भवन्ति स्वाभाविके वसुमतिश्रुतिभिर्विभाव्ये प्रत्युर्महिम्नि भवतीं प्रतिपन्नवासां शङ्खे विमानवहनप्रतिमासमानाः स्तम्भे रमप्रभृतयोऽपि वहन्ति सत्त्वाः सम्भावयन्मधुरिपुः प्रणयानुरोधात् वक्षस्थलेन वरुणालयराजकन्यां विश्वम्भरे बहुमुखप्रतिपन्नभोगः शेषात्मना तु भवतीं शिरसा दधाति क्रीडावराहदयिते कृतिनः क्षितीन्द्राः सङ्क्रन्दनस्तदितरेऽपि दिशामधीशाः आमोदयन्ति भुवनान्यलिकाश्रितानाम् अम्ब त्वदङ्घ्रिरजसां परिणामभेदैः भूतेषु यत्त्वदभिमानविशेषपात्रं पोषं तदेव भजतीति विभावयन्तः भूतं प्रभूतगुणपञ्चकमाद्यमेव प्रायो निदर्शनतया प्रतिपादयन्ति कान्तस्तवैष करुणाजलधिः प्रजानाम् आज्ञातिलङ्घनवशादुपजातरोषः आह्नाय विश्वजननी क्षमया भवत्या सर्वावगाहनसहसाम् उपयात्यवस्थाम् आश्वासनाय जगतां पुरुषे परस्मिन् आपन्नरक्षणदशामभिनेतु कामे अन्तर्हितेतरगुणादबला स्वभावात् औदन्वते पयसि मज्जनमभ्यशैनैषीः
पूर्वं वराहवपुषा पुरुषोत्तमेन प्रीतेन भोगि सदने समुदीक्षितायाः पादाहतः प्रलयवारिध यस्तवासन् उद्वाहमङ्गलविधेरुचिरा मृदङ्गाः व्योमातिलङ्घिनि विभो प्रलयाम्बुराशौ वेषान्तलेश इव मातुमशक्यमूर्तेः सद्यः समुद्रवसने सरसैरकार्षीः आनन्दसागरमपारम् अपाङ्गपातैः दंश्राविदारितमहासुरशोणिताङ्कैः अङ्गैः प्रियस्तव दधे परिरम्भलीलां सा ते पयोधिजलकेलिसमुत्थितायाः सैरन्ध्रिकेव विदधे नवम् अङ्गरागम् अन्योन्यसंवलनजृम्भिततूर्यघोषैः संवर्तसिन्धुसलिलैर्विहिताभिषेका एकातपत्रयसि विश्वमिदं गुणैः स्वैः अध्यास्य भर्तुरधिकोन्नतम् अंसपीठं भर्तुस्तमालरुचिरे भुजमध्यभागे पर्यायमौक्तिकवती पृषतेः पयोधेः तापानुबन्धशमनी जगतां त्रयाणां तारापथे स्फुरसि तारकिता निषेव आसक्तवासवशरासनपल्लवैस्त्वां समृद्धये शुभतटिद्गुणजालरम्यैः देवेश दिव्यमहिषीं धृतसिन्धुतोयैः जीमोतरत्नकलशैरभिषिञ्चतिद्यौ आविर्मध्ये अमरदन्तिभिरुह्यमानां रत्नाकरेण रुचिरां शरणागुणेन मातस्त्रिलोकजननीं वनमालिनीं त्वां मायावराहमहिषीम् अवत्यन्ति सन्तः निष्कण्टकप्रशमयोगिनिषेवणीयां छायाविशेषपरिभूतसमस्ततापां स्वर्गापवर्गसरणिं भवतीमुशन्ती स्वच्छन्दसूकरवधूमवधूतपङ्कां गण्डोज्ज्वलां गहनकुन्तलदर्शनीयां शैलस्तनीं तरलनिर्झरलम्बहारां श्यामां स्वतस्त्रियुगसूकरगेहिनि त्वं व्यक्तिं समुद्रवसनामभयीं बिभर्षि निस्संशयैर्निगमनि विष्णुपत्नी प्रख्यापितं भृगुमुखैर्मुनिभिः प्रतीतैः पश्यन्त्यनन्यपरधीरसंस्तुतेन सन्तः समाधिनयनेन तवानुभावं सञ्चोदिता करुणया चतुरः पुमार्थान् यातन्वती विविधमन्त्रगणोपगीता सञ्चिन्त्य सेव सुमतिस्थिरभक्तिबन्धैः अन्तर्बहिश्च बहुधा प्रणिधानदक्षैः क्रीडागृहीतकमलादिविशेषचिह्नां विश्राणिताभयकरां वसुधे सभौतिं दौर्गत्यदुर्विषविनाशसुधानदीं त्वां सञ्चिन्तयन्हि लभते धनधाधिकारम् परम्परितादमर्षात् उत्तंसितेन हरिं मञ्जलिना प्रदृश्यम् आकस्मिकोऽयमधिगम्य यति प्रजानाम् अम्ब त्वदीयकरुणापरिणाम एव प्रत्येकमब्धनियतैरपि दुर्व्यपोहात् प्राप्ते विशाखसमये जनितानुतापात् नित्यापराधा निवहाच्छकितस्य जन्तोः गन्तुं मुकुन्दचरणौ शरणं क्षमे त्वम्।
त्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे संसारतन्त्रवहनेन विलम्बमाने रक्षाविधौ तनुभृतामनघानुकम्पा मातः स्वयं वितनुषे महतीमपेक्षां धर्मद्रुहं सकलदुष्कृतिसार्वभौमम् आत्मानभिघ्नम् अनुतापलवोज्झितं मां वैतानसूकरपतेश्चरणारविन्दे सर्वं सहेननु समर्पयितुं क्षमात्वं तापत्रयं निरवधिं भवतीतयाद्राः संसारघर्मजनितां सपदि क्षिपन्तः मातर्भजन्तु मधुरामृतवर्षमैत्रीं मायावराहदयिते मयिते कटाक्षाः पत्युर्दक्षिणपाणिपङ्कजपुटे विन्यस्तपादाम्बुजा वामं पन्नगसार्वभौमसदृशं पर्यङ्कयन्तीं भुजं पोत्रस्पर्शलसत्कपोलफलका पुल्लारविन्देक्षणा सा मे पुष्यतु मङ्गलान्यनुदिनं सर्वाणि सर्वं सः अस्येशाना जगति इति या श्रूयते विष्णुपत्नी तस्या स्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या श्रद्धाभक्तिप्रचय गुरुणा चेतसा संस्तुवानो यद्यत्कामः सपति लभते तत्र तत्र प्रतिष्ठाम् अस्येशाना जगत इति या श्रूयते विष्णुपत्नी तस्या स्तोत्रं विरचितमिदं वेङ्कटेशेन भक्त्या श्रद्धाभक्तिप्रचय गुरुणा चेतसा संस्तुवानो यद्यत्कामः सपदि लभते तत्र तत्र प्रतिष्ठाम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।